नमस्कार मित्राणि, अस्यां शृङ्खलायां भवतां समेषां सुस्वागतं। भवन्तः निश्चितरूपेण जानन्ति एव सीटेट् अर्थात् केन्द्रीयशिक्षकयोग्यतापरीक्षा डिसेम्बर् मासे आयोजिता भविष्यति। अतः अद्यारभ्य भवन्तः अभ्यासरताः, सज्जीकृताः, सन्नद्धाश्च भवन्तु। सीटेट् परीक्षाकृते अयम् अस्माकं लघुप्रयासः। एतेन वीडियो माध्यमेन भवन्तः न्यूनमेव उपकृताः भविष्यन्तीति मन्ये। अस्यां शृङ्खलायां गतवर्षस्य प्रश्नपत्रम् आधारीकृत्य अनुच्छेदविभागसम्बन्धिता तथा पेडागजिसम्बन्धिताः कुल 30 प्रश्नाः अर्थात् 30 क्वश्चन् सन्ति। तर्हि कालविलम्बं न कृत्वा साक्षात् प्रश्नपत्रं प्रति गच्छामः। पश्यन्तु, इदं प्रश्नपत्रं जुलै मासस्य 2013 वर्षस्य वर्तते। अस्मिन् प्रश्नपत्रे प्रथमे एकः गद्यविभागतः अनुच्छेदः प्रदीयते। भवन्तः एनम् अनुच्छेदं स्क्रीन्शाट् नीत्वा पठितुं शक्नुवन्ति। तर्हि प्रथमप्रश्नः, कः आत्मनम् अनुगृहीतं कर्तुम् इच्छति? अस्य उत्तरं भविष्यति शिबिनां राजा, अर्थात् ऑप्शन ए, शिबिनां राजा आत्मनम् अनुगृहीतं कर्तुम् इच्छति। द्वितीयप्रश्नः, ब्राह्मण इत्यर्थे अनुच्छेदे कः शब्दः प्रयुक्तः? ब्राह्मण इत्यर्थे ऑप्शन डी, विचरण इति शब्दः अनुच्छेदे प्रयुक्तः वर्तते। ब्राह्मण अर्थात् भ्रमणं कुर्वन्, विचरण अर्थात् विचरणं कुर्वन्। द्वयोः पदयोः अर्थः समानः वर्तते। अतः ब्राह्मण इत्यस्य कृते विचरण इति पदम् अनुच्छेदे प्रयुक्तः। लेप् प्रत्ययः कस्मिन् पदे प्रयुक्तः? तर्हि लेप् प्रत्ययः यत्र भवति तत्र धातुपूर्वे उपसर्गः भवति तथा धातु अनन्तरं प्रत्ययः भवति। अर्थात् प्रथमे उपसर्गः, तदनन्तरं धातु, तदनन्तरं प्रत्ययः भवति इति लेप् प्रत्ययक्षेत्रे। तर्हि 4 ऑप्शन् प्रदीयन्ते। प्रथम ऑप्शन् मध्ये पश्यामः बाल्यात्, अत्र लेप् प्रत्ययः नास्ति। द्वितीय ऑप्शन् मध्ये विज्ञाय, अत्र लेप् प्रत्ययः अस्ति। कथं न, प्रथमे वि उपसर्ग वर्तते, तदनन्तरं ज्ञा धातु वर्तते, तदनन्तरं लेप् प्रत्ययस्य अवशेषः अर्थात् अवशिष्टः य वर्तते। तर्हि अस्य प्रश्नस्य उत्तरं किं भविष्यति? विज्ञाय भविष्यति। तदनन्तरं विसर्गसन्धेः उदाहरणम् अस्ति। अत्रापि द्रष्टुं शक्यते विसर्गसन्धेः उदाहरणं किं? दुष्करम् एव। तर्हि अत्र विसर्गसन्धिः नास्ति। गात्रेष्वपि अत्र यणसन्धिः अस्ति। कथं न, गात्रेषु धन अपि गात्रेष्वपि भवति। तदनन्तरं सी ऑप्शन मध्ये द्रष्टुं शक्यते आशान्वितः। आशान्वितः अत्र आशाधन अन्वितः, अत्र दीर्घसन्धिः अस्ति। तदनन्तरं चक्षुर्दानम्, अत्र विसर्गसन्धिः अस्ति। अतः अस्य प्रश्नस्य उत्तरं विसर्गसन्धिः भविष्यति। कथं न, चक्षुः जग् धन दानं किं भवति? चक्षुर्दानम्। इदं विसर्गसन्धेः उदाहरणं वर्तते। तदनन्तरं असौ पुत्रवत् प्रजाः पालयति स्म वाक्ये असौ सर्वनामपदं कस्मै प्रयुक्तम्? असौ सर्वनामपदं प्रयुक्तं वह्धिस्वत्ताय, ऑप्शन बी, वह्धिस्वत्ताय। तदनन्तरं अभीष्टानि वस्तूनि प्राप्य के सन्तुष्टा भवन्ति स्म? के सन्तुष्टा भवन्ति स्म? अस्य उत्तरं भविष्यति अर्थिनः, ऑप्शन बी, अर्थिनः। अभीष्टानि वस्तूनि प्राप्य अर्थिनः सन्तुष्टा भवन्ति स्म। तदनन्तरं 7मः प्रश्नः, कस्य दानशीलताम् आकर्ण्य जनाः तं देशं
आयन्ति स्म। कस्य न बोधिसत्त्वस्य दानशीलताम् आकर्ण्य जनाः तं देशम् आयन्ति स्म। ऑप्शन डी सम्यक् उत्तरम्। तदनन्तरं विप्रः किम् इच्छति स्म? विप्रः किम् इच्छति? न, विप्रः चक्षुर्दानम् इच्छति स्म। अत्र किञ्चित् त्रुटिः भवति प्रश्नमध्ये, इच्छसि जातं परन्तु इच्छति भविष्यति। तदनन्तरं शक्रः किं परीक्षितुम् इच्छति स्म? शक्रः किं परीक्षितुम् इच्छति स्म? दानशीलतां परीक्षितुम् इच्छति स्म। तदनन्तरं पद्यविभागत प्रश्नः आयन्ति, यत् अनुच्छेदरूपेण प्रदीयते। कथम् एनमपि भवन्तः स्क्रीन्शाट् नीत्वा पठितुं शक्नुवन्ति। तदनन्तरं प्रश्नः द्रष्टुं शक्यते। पश्यन्तु, केन समं तपः न अस्ति? केन समं तपः न अस्ति? न सत्येन समं तपः न अस्ति। अनुद्वेगकरम् इति अत्र कस्य विशेषणम् अस्ति? अनुद्वेगकरम् इति वाक्यस्य विशेषणम् अस्ति। तदनन्तरं कस्मिन् पदे दीर्घसन्धि अस्ति? ऑप्शन ए न धन अस्ति। अस्मिन् पदे एव दीर्घसन्धि अस्ति। कथं? न धन अस्ति। अत्र अकार तथा अकार मेलनेन किं भवति? न आकार भवति, अतः दीर्घसन्धि अस्ति। नञ् तत्पुरुषसमासस्य उदाहरणम् अस्ति किं? न अनुद्वेगकरं नञ् तत्पुरुषसमासस्य उदाहरणम् अस्ति, यथा न वेगकरम् अनुद्वेगकरम्। तदनन्तरं मनुष्यं किं प्रह्लादयति? मनुष्यं मधुरवाणी एव प्रह्लादयति, अतः अस्य उत्तरं भविष्यति ऑप्शन डी मनुष्ये मधुरवाणी प्रह्लादयति। तदनन्तरं पंचदश प्रश्नः, नास्ति विद्या समं चक्षुः इति वाक्यस्य समानार्थकं वाक्यं भवति किं? न सर्वस्य लचनं शास्त्रं। सर्वस्य लचनं शास्त्रमेव नास्ति विद्या समं चक्षुः इत्यस्य वाक्यस्य समानार्थकं वाक्यं वर्तते। तदनन्तरं पेडागजी सम्बन्धितः प्रश्नः आयाति। कोऽपि छात्रः अनुकरणापेक्षया मूलरूपेण रचनात्मकं लेखनं लिख्यति, इदं किं कथ्यते? पश्यन्तु, कश्चन छात्रः अस्ति, सः अनुकरणं न करोति, कस्यापि लेखनस्य अनुकरणं न करोति, परन्तु मूलरूपेण स्वचिन्तनेन तथा रचनात्मकशैल्या लेखनं लिखति, तर्हि किं भविष्यति? तत् किं भविष्यति? न सृजनात्मकं लेखनं भविष्यति। तदनन्तरं अधिगमनान्तर्गत विभिन्नक्षेत्रेषु किं क्षेत्रम् उच्चस्तरीयचिन्तनेन सम्बन्धं? किं क्षेत्रम् उच्चस्तरीयचिन्तनेन सह सम्बन्धः भविष्यति? न मूल्याङ्कनात्मकम् उच्चस्तरीयचिन्तनेन सह सम्बन्धितः भविष्यति। तदनन्तरं साहित्यशिक्षणे किं सर्वाधिकं महत्त्वपूर्णं? साहित्यशिक्षणे पाठस्य सन्दर्भः एव सर्वाधिकं महत्त्वपूर्णं भवति। तदनन्तरं शब्दार्थज्ञानार्थं किं समुपयुक्तं? शब्दार्थज्ञानार्थं किं समुपयुक्तं भवति? न ऑप्शन डी विविधसन्दर्भेषु शब्दप्रयोगः एव सम्यक् उपयुक्तं भवति। तदनन्तरं व्याकरणशिक्षणार्थं किं सर्वाधिकं महत्त्वपूर्णं भवति? ऑप्शन बी विभिन्नसन्दर्भेषु पाठ्यबिन्दूनाम् अभ्यासः एव व्याकरणशिक्षणार्थं सर्वाधिकं महत्त्वपूर्णं भवति। तदनन्तरं अभिप्रेरकलेखनं निम्नलिखितेषु कुत्र अन्तर्निहितम् अस्ति? कुत्र अन्तर्निहितं भवति? न कार्यमूल्याङ्कनं सम्पादकं प्रति पत्राणि। अत्र अभिप्रेरकलेखनं
अन्तर्निहितम् अस्ति। तदनन्तरं छात्राणां बहुविधज्ञानकौशलविकासार्थं शिक्षकाणां कृते कः मार्गः उत्तमः? कः मार्गः उत्तमः भवति न छात्राः पाठ्यांशम् अधिकृत्य स्वयं नूतनचिन्तनशीलप्रश्नानां निर्माणार्थं प्रेरयितव्या इति शिक्षकाणां कृते उत्तममार्गः भवति। तदनन्तरं शीर्षकवाक्येन अभिप्रायः अस्ति। शीर्षकवाक्येन अभिप्रायः भवति अनुच्छेदस्य प्रमुखविचारः। पश्यन्तु कुत्र चेत् अनुच्छेदः प्रदीयते तत्रापि शीर्षकवाक्यं प्रदीयते अर्थात् टाइटल प्रदीयते। तर्हि टाइटल माध्यमेन नाम किं पश्यामः न टाइटल द्वारा इति अभिप्रायः भवति यत् अनुच्छेदे किं प्रयुक्तम्, अनुच्छेदे प्रमुखविचारः किं वर्तते। तर्हि शीर्षकवाक्येन अभिप्रायः अस्ति किं न अनुच्छेदस्य प्रमुखविचारः। तदनन्तरं छात्राः शान्तिपूर्णजीवनाय अभिप्रेरिताः भवेयुः, परस्परं मिलित्वा वसेयुः, अन्येषां कृते च कार्यं कर्तुं सज्जिताः भवेयुः इति एतैः भावैः सम्बन्धः शिक्षा कथ्यते मूल्यशिक्षाः। मूल्यशिक्षाद्वारा छात्राः शान्तिपूर्ण जीवनयापनं कर्तुम् इच्छन्ति, परस्परं मिलित्वा निवसन्ति तथा अन्येषां कार्यं कृते ते सज्जिताः भवन्ति। तदनन्तरं पाठ्यवस्तु निहित विभिन्न शब्दानां साहाय्येन नूतनानाम् अपरिचितानां शब्दानाम् अर्थज्ञानप्रक्रिया केन कौशलेन सम्बद्धा अस्य उत्तरं भविष्यति पठनेन सम्बद्धः, ऑप्शन सी। तदनन्तरम् अवबोधनात्मकं परीक्षणम् इत्यर्थं किं सर्वाधिकं महत्त्वपूर्णं? किं सर्वाधिकं महत्त्वपूर्णं भवति न ऑप्शन बी सन्दर्भस्य ज्ञानमेव अवबोधनात्मकं परीक्षणम् इत्यर्थं सर्वाधिकं महत्त्वपूर्णं भवति। तदनन्तरं वाचनसन्दर्भ सञ्चयकौशलेन अभिप्रायः अस्ति किम्? अस्य उत्तरं भविष्यति टिप्पणी निर्माणं, नोट् मेकिङ्ग्। तदनन्तरं भाषणकौशल मूल्याङ्कनार्थम् अनिवार्यं। किमर्थम् अनिवार्यं न सम्भाषणं च कृते अनिवार्यं भवति। तदनन्तरं गृहकार्यस्य मुख्य उद्देश्यः अस्ति, गृहकार्यस्य मुख्य उद्देश्यः अस्ति ऑप्शन सी पठितपाठान् अधिकृत्य अभ्यासं कुर्युः। तदनन्तरम् अन्तिमप्रश्नः वाचन अभ्यास समये कोऽपि छात्रः पाठागतस्य शब्दस्य स्थाने किमपि अन्यं शब्दं वदति, अध्यापकेन किं कर्तव्यम्? अध्यापकेन किं कर्तव्यं न छात्रः सम्पूर्णम् अंशं पठेत् इति विचार्य तत्क्षणं किमपि न वक्तव्यं, यद्वारा स ज्ञातुं शक्नोति यत् कः शब्दः कुत्र प्रयुक्तः भवति तथा शब्दस्य त्रुटिद्वारा सः अर्थम् अवगन्तुं न शक्नोति। ततो हि छात्रः सम्पूर्णम् अंशं पठेत् इति विचार्य तत्क्षणं किमपि न वक्तव्यम् इति अध्यापकस्य कर्तव्यं भवेत्। इत्थं रूपेण कुल 30 प्रश्नाः आसन्। भवन्तः नूनमेव अस्माकं चैनल सब्स्क्राइब कुर्वन्तु। धन्यवादाः। नमो नमः। पुनः मिलामः।